गतं कलयति कलुषं मातृकुखौ स्थितमां जे निद्रागुणमध्ये कथयति नितरां जाठरो जातविदं यद् यद् वै तत्र दुःखं शकयति नितरां शक्यते तेन वक्तो क्षन्तव्यमपराधं शिव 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 भो श्रीमहादेव शम्भो नागेन्द्रहाराय त्रिलोचनाय भस्मङ्गरागाय महेश्वराय नित्याय दिगम्बराय तस्मै नकाराय नमः शिवाय शिवनाथाय କଟା ଦେଇ, नमो କଟା। नमः। ଆଉ କତା ଦେବି? ନନାଙ୍କୁ ଦବୁ। ରଖିଥା, ରଖିଥା, ଟିକେ ରଖିଥା। ନମ ହଉ। ओम महानिराजनाय नमः गन्धपुष्पभ्यं नमः अधिपते नमः सम्प्रतिग्रहित्य महारुद्राय नमः शिवाय सोमनाथाय नमः कर्पूरगौरं करुणावतारं संसारसारो भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि कर्पूरपूरेण मनोहरेण ନେଇ ଆସ, ନେଇ ଆସ। सुवर्णपात्र दरसंस्थितेन प्रदीपभासां सहसागतेन नीराजनते पुरतश्च कुर्वे महारुद्राय नमः शिवाय तुलसी समनाथाय महानिराजनाथाय कर्पूर आरत्रिकं समर्पयामि। आरत्रिकार्थप्रतिः।